सत्यस्य स्वात्मनः सङ्गः सत्यस्य परमात्मनः सत्यस्य च गुरोः सङ्गः सच्छास्त्राणां तथैव च सत्यस्य स्वात्मनः सङ्गः सत्यस्य परमात्मनः सत्यस्य स्वात्मनः सङ्गः सत्यस्य परमात्मनः सत्यस्य स्वात्मनः सङ्गः सत्यस्य परमात्मनः सत्यस्य च गुरोः सङ्गः सच्छास्त्राणां तथैव च सत्यस्य च गुरोः सङ्गः सच्छास्त्राणां तथैव च सत्यस्य च गुरोः सङ्गः सच्छास्त्राणां तथैव च सत्यस्य स्वात्मनः सङ्गः सत्यस्य परमात्मनः सत्यस्य च गुरोः सङ्गः सच्छास्त्राणां तथैव च सत्यस्य स्वात्मनः सङ्गः सत्यस्य परमात्मनः सत्यस्य च गुरोः सङ्गः सच्छास्त्राणां तथैव च सत्यस्य स्वात्मनः सङ्गः सत्यस्य परमात्मनः सत्यस्य च गुरोः सङ्गः सच्छास्त्राणां तथैव च